जायमानोऽन्नाङ्केतुषसामेऽग्रे भागम् देवेभ्यो विदधाध्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः सुमङ्गलीयम् वधूरिमाकम् समेत पश्यता सौभाग्यमस्यै तत्त्वायासास्त्वम् विपरेतना। Happy and prosperous New Year. नूतन वर्षे सुख संतोष प्राप्तिरस्तु। नूतन वर्षे सर्व कार्य निर्विघ्नेन परिपूर्णता सिद्धिरस्तु। नूतन वर्षे देवाधिराज स्वामी कृपा कटाक्ष फल सिद्धिरस्तु। नूतन वर्षे आयुरारोग्य अभिवृद्ध्यता फल सिद्धिरस्तु। नूतन वर्षे समस्त सन्मंगलानि भवन्तु तथास्तु।